पतिभिर्वृतं देवसुरै सदा वंद्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचं सदा। कवचं गृणिः पातु शिरो देशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानु अर्क पातु तथा जिह्वं पातु जगन्नाथ कंठं पातु विभावसु स्कंधौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्तांडो गुल्फो पातु त्विशाम्पतिः
वाचम ध्यानम उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्ता बालखिल्यादिभिर्वृतम् देवसुरैः सदा वंद्यम् ग्रहैश्च परिवेष्टितम् ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचम् सदा। शिरोदेशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानु अर्क पातु तथा जगन्नाथ कंठं पातु विभावसु स्कंधौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् शांपति ही। पादौ भद्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयतयामं तं कञ्ची भाकरः स्तोत्रेणानेन संतुष्टो बालखिल्यादिभिर्वृतः साक्षात् वेदमयो देवो रथारूढः समागतः तं दृष्ट्या सह स्तोथाय दण्डवत् तदा वेदमूर्तिः महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणास्तापितं पूर्वं यथा यमाविवर्जितम् ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः यज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा संपन्नः सूर्यलोकमवाप्नुयात्।
असुरै सदा वंद्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचं सदा। कवचं गृणीः पातु शिरोदेशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानु अर्क पातु तथा। कंठं पातु विभावसु स्कंधौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्तिनी ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्तांडो गुल्फो पातु त्विशाम्पतिः। कवचं संपूर्णम्।
अखिल्यादिभिर्वृतं देवसुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचं सदा। शिरो देशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानु अर्क पातु तथा विभावसु स्कंधौ ग्रहपति पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्तिनी ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्तांडो गुल्फौ पातु त्विशाम्पतिः संपूर्णम्।
कवचम् ध्यानम् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्ता बालखिल्यादिभिर्वृतम् देवसुरैः सदा वन्द्यम् ग्रहैश्च परिवेष्टितम् ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचं सदा। कवचं गृणिः पातु शिरोदेशं सूर्यः पालं च पातु मे आदित्योलोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानु अर्क पातु तथा जिह्वं पातु जगन्नाथ कंठं पातु विभावसु स्कंधौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्तिनी ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्तांडो गुल्फौ पातु त्विशाम्पतिः पवित्रं पापनाशनं यः पठेत् शृणुयात्
ऊर्जं ध्यानं उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्ता वालखिल्यादिभिर्वृतं देवसुरैः सदा वंद्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचं सदा। कवचं गृणिः पातु शिरोदेशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानु अर्क पातु तथा जिह्वं पातु जगन्नाथ कंठं पातु विभावसु स्कंधौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्तिनी ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्तांडो गुल्फो पातु त्विशाम्पतिः संपन्नः सूर्यलोकमवाप्नुयात्।
सावंद्यं ग्रहेश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचं सदा। कवचं गृणिः पातु शिरोदेशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानु अर्क पातु तथा। जगन्नाथ कंठं पातु विभावसु स्कंधौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। पादौ भद्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते। आयतयामं तं कञ्ची भाकरः स्तोत्रेणानेन संतुष्टो बालखिल्यादिभिर्वृतः। साक्षात् वेदमयो देवो रथारूढः समागतः तं दृष्ट्या सह स्तोथाय दण्डवत् तदा। वेदमूर्तिः महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणास्तापितं पूर्वं यथा यमाविवर्जितम्। ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः यज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। आदित्य।
अहिल्यादिभिर्वृतं देवसुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचं सदा। शिरोदेशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानु अर्क पातु तथा जगन्नाथ कंठं पातु विभावसु स्कंधौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् शांपतिः। पादौ भग्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते आयतयामं तं कञ्ची भाकरः स्तोत्रेणानेन संतुष्टो बालखिल्यादिभिर्वृतः साक्षात् वेदमयो देवो रथारूढः समागतः तं दृष्ट्या सह स्तोथाय दण्डवत् तदा वेदमूर्तिः महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणास्तापितं पूर्वं यदा यमाविवर्जितम् ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः यज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। पवित्रं पापनाशनं यः पठेत् शृणुयात्।
कवचम् ध्यानम् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्ता बालखिल्यादिभिर्वृतम् देवसुरैः सदा वन्द्यम् ग्रहैश्च परिवेष्टितम् ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचम् सदा। कवचम् गृणिः पातु शिरोदेशम् सूर्यः पालन् च पातु मे आदित्योलोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानु अर्क पातु तथा जिह्वं पातु जगन्नाथ कंठं पातु विभावसु स्कंधौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्तिनी ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्तांडो गुल्फौ पातु त्विशाम्पतिः पवित्रं पापनाशनं यः पठेत् शृणुयात्।
ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचं सदा। कवचं गृणिः पातु शिरोदेशं सूर्यः पालं च पातु मे आदित्योलोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानु अर्क पातु तथा। जगन्नाथः कंठं पातु विभावसु स्कंधौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। पादौ भद्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते। आयतयामं तं कञ्चि भाकरः स्तोत्रेणानेन संतुष्टो बालखिल्यादिभिर्वृतः। साक्षात् वेदमयो देवो रथारूढः समागतः तं दृष्ट्या सह स्तोथाय दण्डवत् सूर्यस्याग्रेस्तु वत्तदा। वेदमूर्तिः महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणास्तापितं पूर्वं यतायमाविवर्जितम्। ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः यज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। सन्निधौ इदं स्तोत्रम्